नमस्कार मित्राणि शुभसन्ध्या। कान्ट्राक्ट् हैस्कूल् टीचर् विंशति द्वाविंशति निमित्तं ये सिद्धतां कुर्वन्ति तेषां कृते एव अद्यतन मोक् टेस्ट् अस्ति। सन्दर्भे वयं चर्चां कुर्मः संस्कृतभाषामनोविज्ञानं पुनश्च संस्कृतशिक्षणपद्धतीनां सम्पर्के। पूर्वमपि मोक् टेस्ट् द्वयमपि वयं निर्मितवन्तः। तद् ऐ बटन् मध्ये तस्य वीडियो वर्तते एव, तत्र गत्वा भवन्तः द्रष्टुम् अर्हन्ति एव। सम्प्रति चर्चां कुर्मः एव तृतीय मोक् टेस्ट् मध्ये पुनश्च 30 प्रश्नानाम् अभ्यासं कुर्मः। व्याकरणसम्पर्कीय पुनश्च संस्कृतसाहित्य इतिहाससम्पर्कीय प्रश्नाः एव शीघ्रम् आनयामः। किञ्चित् कालः गच्छति एव, किन्तु एकम् अथवा वीडियो द्वयं तु तत्सम्बन्धे स्थापयामः एव। अस्तु, सम्प्रति प्रारम्भं कुर्मः एव। प्रथमः प्रश्नः अस्ति, एकं पाठं समाप्य पाठे स्थितान् विभिन्न उपकरणानि विशेष्य पदानि अनुसन्धाय पदत्तमञ्जूषायां लेखितुं छात्रान् निर्दिशति। एतदस्ति उदाहरणम्। इत्युक्ते एका शिक्षिका भवति, सा किं करोति, एकम् अनुच्छेदं पाठयति। चिन्तयतु, एतदेकम् अनुच्छेदम् अस्ति। अनुच्छेदे पाठनात् परं वयं वदामः यत्र यत्र कष्टशब्दः भवति अथवा विशेष्य पदानि सन्ति तानि स्वीकृत्य अधो एकस्मिन् मञ्जूषायां मध्ये लिखतु इति। एतादृशम् उदाहरणं किमस्ति इति। कदाचित् केचन शिक्षकाः क्रियापदानि चित्वा लिखन्तु इति वदन्ति, केचन कर्तृपदानि चित्वा लिखतु इति वदन्ति। तथैव किमपि नाम कार्यं ददाति, तथैव नाम तद् उदाहरणं कस्य वर्तते एव। अत्र पश्यामः चेत् 4 विकल्पाः सन्ति। व्याकरणनियमानां रटनस्थ नियमान् अत्र लेखितुं न वदति, अतः अयं विकल्पः न भविष्यति। व्याकरणनियमानां रटनं न भवति। व्याकरणस्य अध्यापनं, व्याकरणस्य पाठयति चेत् तत्र अत्र इतोपि द्रष्टव्यमस्ति। अनन्तरं चित्वा लेखनात् परं किं वदति एतदपि द्रष्टव्यमस्ति। अनन्तरं सः तत्र नियमान् विषये नाम बोधयति वा किं वदति तदपि द्रष्टव्यमस्ति। अतः कदाचित् एतद् भवितुम् अर्हति, किञ्चित् विकल्पे स्थापयामः। व्याकरण अनुवादपद्धति, एतत् ट्रान्स्लेशन् मेथड् अस्ति, एतत् कदापि न भवति। सन्दर्भव्याकरणं सम्यक् विकल्प चतुर्थे भवति, यतोहि सन्दर्भः अस्ति इत्युक्ते अनुच्छेदः अस्ति। अनुच्छेदस्य पाठनात् परमेव विषयस्य पदानि विषये लेखितुं सः निर्दिशति, अतः सम्यक् विकल्पः अत्र चतुर्थविकल्पः एव भवति। प्रारम्भिकसमये एकं पाठं पाठयति, पाठस्य पाठनात् परं पाठयति, तदेव अस्ति सन्दर्भः इति। पाठनात् परं व्याकरणविषये आगच्छति, अतः तदेव अस्ति एव सन्दर्भव्याकरणम्। अतः सम्यक् विकल्पः चतुर्थे एव भवति अत्र। परवर्ती प्रश्नं पश्यन्तु। लेखनशैल्या परीक्षणं कै प्रश्नैः भवति। के प्रश्नाः भवन्ति इति चिन्तयन्तु एव। लेखनशैल्याः परीक्षणार्थं कश्चन छात्रः लेखने कियत् सुदृढः अस्ति, तस्य लेखनं कियत् सम्यक् अस्ति, एतत् ज्ञातुं कीदृशाः प्रश्नाः भवन्ति। वस्तुनिष्ठप्रश्नाः, सत्यासत्यप्रश्नाः, मेलापकप्रश्नैः, निबन्धात्मकप्रश्नैः। समुचितम् उत्तरं तु प्रायः जानन्ति एव। अत्र समुचितविकल्पः भवति निबन्धात्मकप्रश्नः। निबन्धः इत्युक्ते निबन्धमध्ये तत्र व्याकरणस्य ज्ञानं वयं ज्ञातुं पारयामः। तस्य व्याकरणज्ञानं कियत् अस्ति, भाषायाः सः कीदृशपदानां प्रयोगं करोति, सरलसंस्कृतस्य प्रयोगं करोति अथवा प्रौढसंस्कृतस्य प्रयोगं करोति, एतदपि ज्ञातुं पारयामः। कथनस्य अभिप्रायः लेखनशैल्या परीक्षणार्थं नाम कीदृशाः प्रश्नाः भवन्ति, निबन्धात्मकप्रश्नाः यदि भवन्ति चेत् वयं छात्राणां लेखनकौशलस्य मूल्याङ्कनं कर्तुं शक्नुमः एव। केवलं परीक्षणार्थं समुचितं किमस्ति, वस्तुनिष्ठप्रश्नः एव। वस्तुनिष्ठप्रश्नस्य एव अंशभूतः भवति एव सत्यासत्य मेलाप इत्यादि। छात्रस्य भाषाज्ञानं कियत् अस्ति, तदर्थं समुचितः किं परीक्षणम् अस्ति इत्युक्ते तत्र वस्तुनिष्ठः भवति एव। परीक्षायाः मूर्धन्यस्थानं कः आवहति इत्युक्ते वस्तुनिष्ठप्रश्नः, किन्तु लेखनकौशलस्य मूल्याङ्कनार्थं समुचितं भवति निबन्धात्मकप्रश्नः एव। परवर्ती प्रश्नः अस्ति चतुर्थप्रश्नः। तृतीयप्रश्नः, अधोलिखितेषु किम् एका अवचेतनप्रक्रिया अस्ति यस्य प्रयोगकाले भावसम्प्रेषणार्थं क्रियते। प्रश्न एवं वर्तते, अवचेतन चेतन अवचेतन एवं जानन्ति प्रायः सर्वे एव। अवचेतनप्रक्रियायां किं चलति एव पश्यामः चेत् अवचेतनम् इत्युक्ते अत्र किं भवति, छात्रः शयनरतः भवति अथवा किञ्चित् अमृत अवस्थायां भवति। अहं स्वयम् एकम् उदाहरणं वदामि। एकस्मिन् नाम यत्र अहं पाठयामि तत्र एका नाम आचार्याणां यत् कक्षा भवति, तत्र एका अध्यापिका नाम किञ्चित् निद्रावस्थायाम् आसम्। तस्मिन् समये अन्य अध्यापिके वार्तालापं कुर्वतः एव,
तस्मिन् समये ते मर्कट इति शब्दस्य प्रयोगं कुर्वन्ति। मर्कट इति शब्दं श्रुत्वा या शयनरता आसीत् सा किं करोति तद् लिखति एव, मर्कट इति स्वस्य टिप्पणीपुस्तिकामध्ये लिखति। अनन्तरं सा सूचयति अहं नाम शयनकाले अपि एतद् लिखितवान् इति, मर्कटः इति खातिकामध्ये लिखितवान् इति। एतत् किम् अस्ति, शयन अवस्थायाम् आसीत्, सा अवचेतनप्रक्रियायाम् आसीत्। चेतनप्रक्रिया, सक्रियप्रक्रिया, अवचेतनप्रक्रिया इत्युक्ते अत्र अस्माकं मस्तिष्कः सामान्यरूपेण कार्यं करोति एव, अस्माकं बाह्यध्वनिं स शृणोति, अवचेतनप्रक्रिया अस्ति। तस्मिन् समये छात्रः किं करोति, तस्मिन् समये किं भवति, अधिगमः न भवति एव। किमर्थम् अधिगमः इत्युक्ते तत्र व्यवहारे परिवर्तनम् आगच्छति। शयनावस्थायाम् अस्मि अहं, मम न लेखनीयम्, एतस्य ज्ञातुं पार्यते, अवचेतनप्रक्रियायां भाषा अधिगमः न भविष्यति। ते किं भविष्यति, भाषा अधिग्रहण, भाषायाः ग्रहणं किन्तु अस्मिन् समये भविष्यति एव, अत्र संशयः नास्ति। यथा सा शिक्षिका कृतवती एव, स्वयं निद्रायाम् आसीत् किन्तु मर्कट इति शब्दं श्रुत्वा स्वस्य टिप्पणीपुस्तिकामध्ये सा लिखितवती एव, सा लिखितवती मर्कट इति। कथनस्य अभिप्राये अनेन भाषा अधिग्रहणं भवति। यथा अभिमन्यु उदाहरणं, प्रह्लादस्य उदाहरणं, ध्रुव इत्यादीनाम् उदाहरणमपि भवन्तः ग्रहीतुम् अर्हन्ति। नाम ते अपि अवचेतन इत्युक्ते मातृगर्भे स्थित्वा अपि भाषा अधिग्रहणं कृतवन्तः एव। द्वितीयभाषा अपि न ग्रहीतुम् अर्हन्ति, भाषिकक्षमता अपि कदापि न भवति। सम्यक् उत्तरमेव भाषा अधिग्रहणं भवति एव। परवर्ती प्रश्नः अस्ति, अत्र विश्वसनीयाः परिणामाः न प्राप्यन्ते। एतेषु कुत्र विश्वसनीयपरिणामः न प्राप्यते, प्राप्तमेव न भवति एव। वस्तुनिष्ठेषु, संयोजकात्मकप्रश्नेषु, सत्यासत्यप्रश्नेषु, निबन्धात्मकप्रश्नेषु। समुचितं विकल्पं यदि पश्यामः, अत्र समुचितविकल्पः चतुर्थविकल्पः एव। यतोहि निबन्धात्मकप्रश्नाः यदि भवन्ति चेत् तत्र वयम् अत्र विश्वसनीयपरिणामः न आगच्छति। उदाहरणरूपेण एकम् उदाहरणम् एव स्थापयामि, पश्यन्तु। यदि प्रश्नः कीदृशः वर्तन्ते, निबन्धात्मकाः सन्ति, तत्र किं भवति, प्रश्नः आगच्छति, रामायणस्य पात्र रामस्य विषये रामस्य चरित्रचित्रणं करोतु। जनानां भिन्नं भिन्नं मतम् अस्ति एव, तत्र कः कीदृशं लेखिष्यति तत्र तस्य उपरि निर्भरं करोति। लेखनकौशलस्य मूल्याङ्कनाय निबन्धात्मकप्रश्नः समीचीनमेव, किन्तु परिणामार्थं न समीचीनं भवति। कश्चन तत्र केवलं रामस्य चरित्रस्थाने इतोपि किमपि लिखिष्यति एव, तत्र शिक्षकाः अपि केचन भवन्ति, ते मापिकां संस्थाप्य कः अधिकं लिखितवान् तस्मै तथैव अङ्कान् अपि नाम प्रददान्ति। यथा वयं पश्यामः एव, शिक्षाशास्त्रीपरीक्षामध्ये भवतु, आचार्यपरीक्षामध्ये भवतु, निबन्धात्मकप्रश्नाः भवन्ति, किन्तु तत्र यः परिणामः आगच्छति सः परिणामः योग्यः न भवति। अतः पुनश्च चयनपरीक्षा भवति एव, PhD निमित्तं भवतु अथवा शिक्षाशास्त्रीप्रवेशिकापरीक्षा, तत्र चयनपरीक्षा चलति। किमर्थम् इत्युक्ते तत्र वस्तुनिष्ठप्रश्नाः भवन्ति, ते प्रश्नाः विश्वसनीयाः भवन्ति, तस्य परिणामः अपि विश्वसनीयः भवति। अतः सम्यक् उत्तरम् अत्रैव चतुर्थविकल्पः भवति। पञ्चमं प्रश्नं प्रति गच्छामः। भवान् शिक्षकरूपेण कथं छात्राणां पठनविषयिणीं रुचिं वर्धयितुं शक्नोति। सामान्यरूपेण प्रश्नः अस्ति, एकः शिक्षकः भवान् अथवा भवति, इदानीं छात्राणां कथं नाम शिक्षणे अभिरुचिं वर्धयितुम् अर्हति एव। ते पठितुं न इच्छन्ति, तदर्थं भवन्तः किं कर्तुम् अर्हन्ति एव। सामान्यरूपेण प्रश्नः एवमेव अस्ति एव। तान् पाठ्यपुस्तकमात्रं पठितुं निर्दिश्य केवलं पाठ्यपुस्तकानि पठितुम् आदेशं दास्यति, निर्देशः तु कदापि न दातव्यः, अतः अयं विकल्पः न भवति। पाठ्यपुस्तकमध्ये शिक्षा सीमिता न भवति। पाठानां कारयित्वा सारांशानां कण्ठस्थीकरणं पाठयिष्यति, अनन्तरं सारांशकण्ठस्थीकरणं, निर्देशः न दातव्यः अपि छात्राणां कृते, कण्ठस्थीकरणमपि न दातव्यः एव। रुच्युत्पादकानां वयोपायगिकबालसाहित्यानाम् उपयोगम् इत्युक्ते तेषां रुचि अनुसारं बालसाहित्यानां व्यवहारनिमित्तं सूचयामः। अयं विकल्पः कदाचित् भवितुम् अर्हति एव। पाठस्य मातृभाषया अनुवादं कृत्वा प्रश्नानाम् उत्तराणि अधिगन्तुं निर्देशः न दातव्यः एव, अतः सम्यक् विकल्पः अत्र तृतीय एव भवति एव। किञ्चित् प्रश्नम् अधिगच्छन्ति चेत् स्वयं भवन्तः अपि उत्तरयितुम् अर्हन्ति एव। परवर्ती प्रश्नं पश्यामः। व्याकरणशिक्षणे अनौपचारिकशिक्षणविधिः वर्तते। व्याकरणशिक्षणे अनौपचारिकरूपेण का शिक्षणविधिः प्रचलति एव। प्रश्नः एवं प्रकारेण अस्ति। अनौपचारिकरूपेण किं पाठयन् नाम किं व्याकरणं पाठनं भवति एव। सूत्रविधि, आगमनविधि, निगमनविधि, भाषासंसर्गविधि। सम्यक् विकल्पः यदि पश्यामः चेत् तत्र समुचितसूत्रविधिः तु न प्रचलति, सूत्राणां रटनं तु नास्ति, अनौपचारिकरूपेण न भवति। यदि रटनं चलति चेत् औपचारिकः भवति एव। आगमनविधिः अपि औपचारिकः, निगमनविधिः अपि औपचारिकः, भाषासंसर्गविधिः एव सम्यक् विकल्पः अत्र भवति। परवर्ती प्रश्नं पश्यन्तु। छात्राणां भाषाधिगमस्य स्तरम् आकलनं कर्तुं निम्नलिखित उपायेषु कः सहायकः भवेत्।
छात्राणां भाषा अधिगमस्य स्तरस्य आकलनं कर्तुम् इच्छन्ति तथा अधस्तनेषु कः सहायकः अस्ति। एकस्य स्मृतिगतकवितायाः शारीरिक अभिनयेन सह उच्चारणं। प्रश्नम् एकवारं पुनश्च पश्यन्तु। भाषा अधिगमस्य स्तरस्य आकलनं कर्तुं तेषां मातृभाषया पाठस्य अनुवादः एव, स्वतन्त्रतया तेषां विचाराणाम् आदानप्रदानस्य, स्वकल्पनायाः अभिव्यक्ति अवसरप्रदानं, पुनश्च कवितायाः काव्यशास्त्रीयतत्त्वानां छात्रैः शोधनं। समुचितं विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र प्रश्नमस्ति भाषा अधिगमस्य स्तरस्य आकलनार्थं समुचित उपायः कः इति। भाषाक्षेत्रे तेषां कियत् दक्षता अस्ति एतद् ज्ञातुं किं कुर्मः एव। समुचितविकल्पं यदि पश्यामः, स्वतन्त्रतया तेषां विचाराणाम् आदानप्रदानस्य, स्वकल्पनायाः अभिव्यक्तेः अवसरप्रदानं। नाम स्वतन्त्ररूपेण वदामः, तेषां विचाराणाम् आदानप्रदानाय सूचयामः, पुनश्च कल्पना अभिव्यक्तिशक्तिः अपि कियत् अस्ति एतद् ज्ञातुमपि वयम् अवसरं दद्मः चेत् तेषां भाषा अधिगमस्य आकलनं कर्तुं शक्नुमः एव। एकवारं पुनश्च पश्यन्तु। भाषा अधिगमस्य स्तरस्य आकलनं कर्तुं किं कुर्मः इत्युक्ते स्वतन्त्ररूपेण तेषां कृते वदामः, विचाराणाम् आदानप्रदानं करोतु, कल्पनाशक्तिः कियत् अस्ति तदर्थमपि ज्ञातुमपि स्व प्रकाशनार्थमपि अवसरं दद्मः एव। परवर्ती प्रश्नः अस्ति पाठसम्पूर्णतया प्रश्नाः क्रियन्ते, वारद्वयं क्रियन्ते इति अभवत् एव भ्रमवशात् अस्ति। पाठसम्पूर्णतया प्रश्नाः क्रियन्ते, पाठसम्पूर्णः अभवत्। इदानीं कीदृशाः प्रश्नाः क्रियन्ते। प्रस्तावनाप्रश्नः न सम्भवति एव, यतोहि प्रस्तावनाप्रश्नः प्रारम्भिके समये आगच्छति। श्यामपट्टप्रश्नाः, प्रश्नोत्तरकौशलप्रश्नाः, प्रवाहकौशलप्रश्नः। पश्यामः चेत् अत्र समुचितविकल्पद्वयं भवति, प्रश्नोत्तरकौशलप्रश्नः अथवा प्रवाहकौशलप्रश्नः इति। परवर्ती प्रश्नं पश्यन्तु। विषयस्य स्थितेश्च ज्ञानस्य आधारेण छात्राः श्रुतस्य परिच्छेदस्य विशिष्टानाम् अर्थम् अभिज्ञातुं शक्नुवन्ति। तथैव श्रुतानां वाक्यानां शब्दानां शब्दसमूहानां च सन्देशस्य घटकानाम् अर्थम् अभिजानन्ति। सन्देशस्य व्याख्यानस्य एवं विधः मार्गः अस्ति। किञ्च सामान्यरूपेण प्रश्नं पश्यन्तु। प्रश्नः अत्यन्तः सरलः अस्ति, केवलम् एवं रूपेण बहु लिखितमस्ति। विषयस्य स्थितस्य ज्ञानस्य आधारेण छात्राः श्रुतस्य परिच्छेदस्य विशिष्टम् अर्थम् अभिज्ञातुं शक्नुवन्ति। इत्युक्ते विषयज्ञानम् अस्ति, तद् परिच्छेदं नाम परिच्छेदस्य विशिष्ट्य विषये यत् अस्ति तद् परिच्छेदमेव नाम पठित्वापि तद् अर्थम् अभिज्ञातुं शक्नुवन्ति। तथैव श्रुतानां वाक्यानां शब्दानां शब्दसमूहानां च सन्देशस्य घटकानाम् अर्थम् अभिजानन्ति, सन्देशस्य व्याख्यानं कुर्वन्ति। एवं विधः मार्गः किम् अस्ति एव पश्यामः चेत् अत्र समुचित उत्तरं भवति अधोगामि उपकौशलम् इति। समुचितविकल्पः अत्र भवति अधोगामि उपकौशलम् इति। अधो तु उपरि सन्देशे गच्छन्ति एव। परवर्ती प्रश्नः अस्ति निगमनविधेः अन्तिमं सोपानं वर्तते। निगमनविधि जानन्ति एव, व्याकरणशिक्षादानार्थं प्रचलति एव। निगमनपद्धतेः अन्तिमं सोपानं किम् अस्ति एव। नियमबोधनं तु प्रारम्भे आगच्छति, नियमस्य स्पष्टीकरणं द्वितीयसोपाने, नियमस्य परीक्षणं तु उदाहरणद्वारा भवति एव तृतीयसोपाने, अतः सम्यक् भवति एव सत्यासत्यं सत्यापनम् इत्युक्ते मूल्याङ्कनम् एव। अतः समुचितविकल्पः अत्र भवति चतुर्थविकल्पः एव। निगमनविधेः अन्तिमं सोपानम् अस्ति सत्यापनम् इति। परवर्ती प्रश्नः अस्ति छात्राणां भाषाविकासार्थं प्रतिपुष्टीकरणार्थम् अधोलिखितेषु मार्गेषु कः श्रेयस्करः। भाषाविकासार्थं प्रतिपुष्टीकरणार्थम् अधोलिखितेषु मार्गेषु कः श्रेयस्करः। छात्राणां त्रुटीनां झटिति एव शिक्षकेण संसूचयन् येषां छात्राणां भाषा व्यवहार अत्यन्त समस्यापूर्ण तेषामेव येषां छात्राणां भाषाव्यवहार अत्यन्त समस्यापूर्ण तेषामेव छात्राणां कृते प्रतिपुष्टिः करणीया। प्रतिपुष्टिः इत्युक्ते फीड्बैक् एव। शिक्षकः त्रुटीनां विश्लेषणं कृत्वा संशोधनस्य कृते योजनाम् अवलम्बेत, तथा च मातृभाषाणां व्यवधानकारणात् ये दोषाः दृश्यन्ते तेषां कृते औदासीन्यं पालयेत्, अथवा कक्षायां छात्राणां दोषा आविष्करणेन तेषां मनः खिद्यते इति चिन्तयित्वा तेषां दोषाणां प्रति औदासीन्यं दर्शयेत्। पश्यामः चेत् तत्र समुचितविकल्पः भवति तृतीयविकल्पः एव। नाम यदा कदापि वयं छात्राणां भाषाविकासार्थं प्रतिपुष्टिः इत्युक्ते फीड्बैक् दद्मः, भाषणं दत्तवान् इदानीं तेषां कृते फीड्बैक् दातव्यमस्ति, तस्मिन् समये अस्माकं किं करणीयं त्रुटीनां विश्लेषणं करणीयं। कियत् स त्रुटिः करोति, कुत्र कुत्र त्रुटिः करोति, विषयस्य विशेषणागत त्रुटिः अस्ति वा, एतद् विश्लेषणमस्ति। विश्लेषणं कृत्वा संशोधनस्य कृते योग्यां योजनाम् अवलम्ब्येत। संशोधननिमित्तमपि
उपयुक्तयोजना अपि करणीया अस्ति। तत्र नाम प्रत्ययानां कथनकाले शुद्धं करोति वा कुत्र कुत्र तथैव वक्तव्यमस्ति, अन्यथा साक्षात् वदति चेत् अपि तस्य मनसि खेदः आगच्छति, कदाचित् इतोपि सः वक्तुं न अर्हति। योजना अवलम्बनीया। अनन्तरं तत्रापि द्रष्टव्यं मातृभाषायाः कारणात् यदि कुत्रचित् संशयः भवति चेत् तत्र न वक्तव्य एव, यतोहि तस्य समाधानं कदापि वयं कर्तुं न शक्नुमः एव। मातृभाषाक्षेत्रे यत्र यत्र अशुद्धता भवति तस्मिन् स्थाने किञ्चित् औदास्यन्यता एव पालयते एव। यथा उत्कलभाषायां कश्चन वदति जजा, यदा यदा स्थाने जदा जदा इति वदति एव, तस्मिन् स्थाने वयं वक्तुं न शक्नुमः। याकुन्देन्दु स्थाने जाकुन्देन्दु इति वदति एव, तत्र वयं किं कर्तुं शक्नुमः? बाल्यकालसमस्या अस्ति, तस्मिन् स्थाने सामान्यरूपेण औदास्यन्यता पालनीयमेव। अतः सम्यक् विकल्पः तृतीयविकल्पः भवति। परवर्ती प्रश्नं प्रति गच्छामः। गद्यशिक्षणे काठिन्यनिवारणं क्रियते। गद्यशिक्षणे काठिन्यनिवारणं कै भवति, नाम के कुर्वन्ति एव? छात्राः केवलं कुर्वन्ति, अध्यापकः करोति, उभयाभ्याम् इत्युक्ते छात्रः अध्यापकः उभयं कुर्वन्ति, न केनापि। पश्यामः चेत् अत्र समुचितविकल्पः भवति उभयाभ्यां। नाम काठिन्यनिवारणं शिक्षकः एकाकी न करोति एव, अध्यापकः न करोति, अध्यापकः छात्रद्वारा करोति एव। नाम कश्चन कष्टशब्दः अस्ति, तस्य समाधानं छात्रद्वारा एव करोति। यदि छात्रः वक्तुं न पारयति तस्मिन् स्थाने वक्तव्यमेव। परवर्ती प्रश्नः अस्ति पाठ्यपुस्तकात् बहिर्गन्तव्यम् इत्युक्ते कः अर्थः? पाठ्यपुस्तकात् बहिर्गन्तव्यम् इत्युक्ते किम् अर्थम् अत्र भवति? पाठ्यपुस्तकस्तरात् किञ्चित् ऊर्ध्वस्तरे पाठनं, पाठ्यपुस्तकम् अतिरिच्य अन्य संसाधनानां व्यवहरणं वितरणं, पाठ्यपुस्तकसमाप्ति आवश्यकता न अत्यन्तं, पाठ्यपुस्तकानां काठिन्यस्तरं छात्राणां बोधस्तरात् बहिः भवति एव। समुचितविकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्यन्तसरलः प्रश्नः। पाठ्यपुस्तकात् बहिर्गन्तव्यम् इत्युक्ते किम् अस्ति? पश्यामः चेत् तत्र समुचितविकल्पः भवति पाठ्यपुस्तकम् अतिरिच्य अन्यसंसाधनानां वितरणमेव। किञ्चित् पाठ्यपुस्तकं पाठयिष्यति एव, पाठ्यपुस्तकात् पाठनात् परं किञ्चित् बहिः विषयेन सह सम्पर्कः स्थापनीयः एव, येन तस्य पाठने रुचिः आगच्छति छात्रस्य। अतः अस्मिन् क्षेत्रे शिक्षकाणां किञ्चित् ध्यानं भवेत् एव। पाठ्यपुस्तक अतिरिच्य अन्यसंसाधनानां वितरणं सामान्यरूपेण करणीयमेव। तदपि NCF 2005 मध्ये अपि उल्लिखितः अस्ति। केवलं पाठयेत् अस्ति तदेव पाठयतु इति नास्ति, किञ्चित् अवश्यम् इतोपि पाठयतु इति तत्रापि स वदति एव। परवर्ती पश्यन्तु। काव्यशिक्षणस्य श्रेष्ठविधिः वर्तते। काव्य इत्युक्ते पद्यशिक्षणस्य सर्वोत्तमविधिः का अस्ति? दण्डान्वय, खण्डान्वय, गीतनाट्य, भाषानुवादविधिः। पश्यामः चेत् तत्र समुचितविकल्पः भवति काव्यशिक्षणस्य श्रेष्ठविधिः भवति दण्डान्वयविधिः। पद्यशिक्षणविधिद्वयमस्ति खलु, दण्डान्वय खण्डान्वय। दण्डान्वयद्वारा सम्पूर्णकाव्यं दण्डरूपेण इत्युक्ते गद्यरूपेण स्थापयन्ति, खण्डान्वय मध्ये प्रत्येकं वाक्यं प्रश्न उत्तररूपेण एव पाठयति। अतः समुचितविकल्पः भवति एव खण्डान्वयविधिः एव। परवर्ती प्रश्नं पश्यामः। सम्भाषणकौशलम् उत्कृष्टतया वर्धयितुं शक्यते। सम्भाषणकौशलम् उत्कृष्टतया वर्धयितुं शक्यते केन एव? यदि छात्राणां कृते दूरः जटिलानां पठितुम् अवसरः दीयते, यदि छात्राः शिक्षकेन प्रस्तुतम् आदर्शम् उच्चारणं शृणुयुः, प्रकृतजीवनपरिस्थिति भाव आदानप्रदानं यदि छात्रे क्रियते, यदि छात्राः सम्भाषणे त्रुटिनिवारणं कुर्युः। समुचितविकल्पं पश्यामः चेत् तत्र समुचितविकल्पः भवति तृतीयविकल्पः एव समुचितः भवति एव। यथा पश्यन्तु, प्रकृतजीवनपरिस्थिति भाव आदानप्रदानार्थं यदि छात्राणां कृते यदि समयः वयं दद्मः, तेन छात्राणां भाषाविकासविषये ज्ञातुं पारयामः। सम्भाषणकौशलम् उत्कृष्टं सम्भाषणकौशलस्य वर्धनार्थं वयं छात्राणां कृते वदामः, भवन्तः प्रकृतजीवनेन सह यत्किमपि अस्ति, यथा भवन्तः आगमनकाले अद्य किम् अभवत्, अद्य किं भोजनं भवन्तः कृतवन्तः इत्यादि विषये भाव आदानप्रदानं कर्तुं यदि छात्राणां कृते वयम् अवसरं दद्मः चेत् भाषणकौशलस्य विकासं कर्तुं शक्नुमः एव। परवर्ती प्रश्नः अस्ति भाषाशिक्षणस्य सिद्धान्तः नास्ति। एतेषु कुत्र भाषाशिक्षणस्य सिद्धान्तः नास्ति इति पृच्छति एव। स्वाभाविकतया सिद्धान्तः, अभ्यासस्य सिद्धान्तः, अनुपातक्रमस्य सिद्धान्तः, निष्क्रियतायाः सिद्धान्तः। सम्यक् विकल्पः पश्यामः चेत् तत्र समुचितविकल्पः भवति एव निष्क्रियतायाः सिद्धान्तः इति। परवर्ती प्रश्नं पश्यामः एव। 17 प्रश्नः अस्ति पार्श्वे स्थिताय सहपाठिने एकस्य वर्षादिनस्य स्व अनुभवविषये वर्णनं कर्तुं शिक्षिका छात्रेभ्यः निर्दिशति। एवं प्रकारकः अभ्यासः
पार्श्वे स्थिताय नाम समीपे कश्चन सहपाठी अस्ति एकस्य वर्षादिनस्य स्व अनुभवविषये वर्णनं कर्तुं शिक्षिका छात्रेभ्यः निर्दिशति। शिक्षिका वर्षादिनस्य अनुभवं वक्तुम् एकस्य छात्रस्य कृते वदति एव। इदानीम् एवं प्रकार अभ्यासः किम् अस्ति एव, कक्षायां कोलाहलमयं करिष्यति तदर्थे वर्णनं करिष्यन्ति। एतत् न भवति कोलाहलकरणम् अस्माकं कक्षां कोलाहलं कर्तुं तु वयं कदापि छात्राणां नाम छात्रान् तु न वदामः एव, अस्माकं लक्ष्यमपि न भवति, अतः अयं विकल्पः न भवति एव। तेषां विचाराणां मौखिक अभिव्यक्तिकरणे विकासः भविष्यति, एतद् भवितुम् अर्हति एव। कक्षायाम् अनुशासनहीनतां जनयिष्यति, अनुशासनसृष्टिः अपि अस्माकं नाम अनुशासनहीनता सृष्टिः अस्माकं लक्ष्यं न भवति। पाठ्यपुस्तकपठनस्य निरसतां दूरीकरिष्यति, एतदपि न भवति। पाठ्यपुस्तकस्य निरसतामपि तदर्थमपि अस्माकं लक्ष्यं न भवति। समुचितविकल्पः अत्र तेषां विचाराणां मौखिक अभिव्यक्तिकरणं विकासं करिष्यति, तेषां भाषणकौशलस्य विकासः भविष्यति। ते किं चिन्तयन्ति, तेषां किं विचारमस्ति, एतेषु विषयेषु ज्ञानं सन्निः आगमिष्यति एव। सम्यक् विकल्पः द्वितीयः एव भवति एव। परवर्ती प्रश्नं पश्यन्तु। उपचारात्मकशिक्षणस्य उद्देश्यं नास्ति। एतेषु कुत्र उपचारात्मकशिक्षणस्य उद्देश्यं नास्ति। उपचारात्मकशिक्षणम् इत्युक्ते किं जानन्ति इति चिन्तयामि। इत्युक्ते यत्र यत्र अशुद्धं भवति, नाम यत्र यत्र छात्रस्य समस्या भवत् तदर्थं तस्यैव निवारणार्थं यत् भवति एव। परीक्षणं, निदानं, स्मृतिसम्पादनं, त्रुटिदूरीकरणं। समुचितं विकल्पं पश्यामः चेत् तत्र सम्यक् विकल्पः भवति परीक्षणम् इति। उपचारात्मकशिक्षणस्य उद्देश्यं न भवति परीक्षणमेव। परीक्षणं करणीयम् अस्माकम् उपचारात्मकशिक्षणस्य उद्देश्यं न भवति एव। परवर्ती प्रश्नः अस्ति, लेखनस्य प्रक्रिया उपागमः आवेष्टितानि करोति। लेखनस्य कः उपागमः सम्यक् इति अत्र पृच्छति एव, अन्य अधिकं नास्ति एव। नवदशः प्रश्नः अस्ति, सम्पादनं, विचारविमर्शनं, संशोधनं, प्रारूपनिर्माणं। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। लेखनस्य प्रक्रिया उपागमः आवेष्टितानि भवति। पश्यामः चेत् तत्र समुचितविकल्पः भवति। प्रारम्भिकसमये किम् आगच्छति, विचारविमर्शं। प्रारम्भिकसमये चिन्तनीयमेव, मम किं करणीयं, किं लेखनीयम् इत्यादि विषये चिन्तनीयमेव। द्वितीये किम् अस्ति, प्रारूपनिर्माणीयम्। इत्युक्ते तत्र सेट्टिङ्ग् करोमि प्रारम्भिकसमये, इत्युक्ते चिन्तयन्तु नारीशिक्षाविषये मम लेखनीयम् अस्ति, एकम् अनुच्छेदः मध्ये कश्चन उक्तवान् एव, नारीशिक्षाविषये किमपि लिखित्वा ददातु इति, जलसम्बन्धे किमपि लिखित्वा ददातु इति, निबन्धः इति। तस्मिन् समये अहं किं कृतं, प्रारम्भिकसमये विचारं कृतवान् किं किं लेखनीयं। तदुपरान्तं किं कृतवान्, ड्राफ्टिङ्ग् कृतवान्, किं तत्र उपक्रमे किं भवेत्, नारीशिक्षायाः आवश्यकता किमर्थम् अस्ति, नारीशिक्षाद्वारा कः लाभः अस्ति, एतेषु विषयेषु ड्राफ्ट् कृतवान् एव, प्रारूपं निर्माणं कृतवान्। तदुपरान्तं किं कृतवान्, संशोधनं। यद्यद् स्थापितवान् तद् सम्यक् अस्ति अथवा नास्ति एतद् अहं कृतवान्, एतत् तृतीये आगच्छति। चतुर्थे किम् अस्ति, एडिटिङ्ग् करणीयम् अस्ति, यत् लिखितवान् तत् सम्यक् अस्ति अथवा नास्ति, अथवा कुत्रचित् व्याकरणदोषः अभवत् वा इत्यादि विषये सामान्यरूपेण एडिटिङ्ग् कृतवान्। अतः समुचितविकल्पः अत्र भवति BDCA। प्रारम्भिकसमये किं करणीयम् अस्ति, विचारं चिन्तनीयं, तदुपरान्तं प्रारूपनिर्माणं करणीयं, तदुपरान्तं पुनश्च संशोधनं करणीयम्, अन्ते एव सम्पादनं करणीयमेव। परवर्ती प्रश्नः अस्ति, माण्टेसरी विधि प्रयोगः भवति। माण्टेसरी पद्धतेः प्रयोगः कुत्र भवति, षड्स्वरवाचने, लेखनशिक्षणे, मौनवाचने, सर्वमेव। समुचितं विकल्पं यदि पश्यामः चेत् तत्र समुचितविकल्पः भवति लेखनशिक्षणे। माण्टेसरी विधेः प्रयोगः अधिकाधिकः भवति लेखनशिक्षणे एव। माण्टेसरी विधि वदति अपि लेखनशिक्षणे माण्टेसरी विधेः प्रयोगद्वारा हस्तकर्णनेत्रयोः कार्यं चलति इति। परवर्ती प्रश्नं पश्यामः, स्वस्य सर्वोत्कृष्टानि पञ्चवस्तूनि स्वपत्राधाने स्थापयन्तु, अन्यानि च अपसारयन्तु इति एका भाषाध्यापिका छात्रान् निर्दिशति। अनन्तरं पञ्चानां वस्तूनां चयनविषये चिन्तनं कर्तुं तान् पृच्छति। एवं विधं चिन्तनम् अस्ति। इत्युक्ते सामान्यरूपेण अवगच्छन्तु। सर्व उत्कृष्टानि पञ्चवस्तूनि स्वपत्राधाने स्थापयन्तु। इत्युक्ते एकं पत्राधानम् एकं बाक्स् करोतु एव। एतद् शिक्षिका किं करोति, लघुबालानां कृते एव एषा प्रक्रिया प्रचलति। लघुबाक्स् करोति, तत्र आवश्यकानि वस्तूनि भवन्ति एव। अनन्तरं सा किं वदति, एतान् वस्तूनि पञ्च वस्तूनि तत्र बाक्स् मध्ये स्थापयतु एव। इदानीं पञ्चवस्तूनां विषये चयनस्य कारणं, चयनविषये चिन्तनं कर्तुं तान् वदति। इदानीं किमर्थं चयनम् एतानि पञ्चवस्तूनि कृतवन्तः, काचित् कश्चन एकं किं करोति, कन्दुकस्य चयनं करोति, कश्चन पाञ्चलिकायाः चयनं करोति। एतादृशस्य चयनस्य किम् आवश्यकमस्ति, एवं सः पृच्छति एव तान्। एतादृशं चिन्तनम् अस्ति।
समकक्षाकलनं स्वयमाकलनम् अध्यापकेन आकलनं समेकीतम् आकलनं सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र समुचितं विकल्पं किं भवति पश्यामः चेत् अत्र समुचितविकल्पः भवति एव द्वितीयविकल्पः स्वयम् आकलनम् इति। इत्युक्ते स्वयं ते स्वस्य आकलनं कर्तुम् अर्हन्ति एव। परवर्ती प्रश्नः अस्ति एव भाषाशिक्षणस्य महत्त्वपूर्णविशेषता भवेत्। भाषाशिक्षणस्य महत्त्वपूर्णविशेषता किम् अस्ति एव विद्यार्थिनां रुचि व्याकरणज्ञानं शुद्ध उच्चारणं व्यावहारिकज्ञानं। पश्यामः चेत् भाषाशिक्षणस्य महत्त्वपूर्णम् उद्देश्यम् अस्ति शुद्ध उच्चारणम् इति एव। शुद्ध उच्चारणम् अस्माकं भाषाशिक्षणस्य कश्चन अत्यन्तं नाम आवश्यकता भवति एव। भिन्नभिन्नं विकल्पानुगुणमेव एतस्य भवति एव। अत्र शुद्ध उच्चारणम् अस्ति, अतः शुद्ध उच्चारणं स्थापयामः। भाषा न पाठयामः, व्याकरणज्ञानं वर्धनाय वयं तु न पाठयामः। व्यवहारज्ञानाय अपि भाषाशिक्षणस्य महत्त्वपूर्णम् उद्देश्यं भवति। व्यवहारे अपि कुशलताम् आगच्छति, तदर्थमपि वयं पाठयितुं शक्नुमः। अतः द्वयं भवितुम् अर्हति अथवा अधिकाधिकचतुर्थः अपि भवितुम् अर्हति एव। व्यावहारिकज्ञानमपि भवतु। परवर्ती प्रश्नः अस्ति अधोलिखितसंसाधनेषु प्राथमिकस्तरे भाषा अधिगमस्य कृते किं सर्वाधिकं महत्त्वपूर्णं। बालसाहित्यं, वृत्तपत्रं, सङ्गणकं, कक्षा, परिवेशवस्तूनि। प्रश्नः अस्ति प्राथमिकस्तरे भाषा अधिगमस्य किं सर्वाधिकं महत्त्वपूर्णं। पश्यामः चेत् अत्र समुचितविकल्पः भवति एव प्रथमविकल्पः एव बालसाहित्यमेव। लघुबालानां कृते यत्किमपि अस्ति तदेव भवति प्राथमिकस्तरे भाषा अधिगमस्य सर्वाधिकं महत्त्वपूर्णमेव। प्राथमिकस्तरे एव बालसाहित्यमेव अत्यन्तं श्रेयस्करं भवति। यतो हि वृत्तपत्रं तु न्यूस् पेपर् तु न जानन्ति एव, सङ्गणकं तु एव ते क्रीडनकम् इति चिन्तयन्ति, कक्षपरिवेशवस्तूनि अपि क्रीडनकम् इति चिन्तयन्ति। तेषां कृते लघुगल्पाः, लघुकथाः, कविताः एव समुचितः भवति एव। परवर्ती प्रश्नः अस्ति व्याकरणस्य प्रमुखं कार्यम् अस्ति। व्याकरणस्य किं मुख्यं कार्यम् अस्ति इति प्रश्नं करोति एव। समाजस्य स्थापना, धर्मस्य प्रधानता, भाषायाः विश्लेषणम्, अर्थस्य संश्लेषणं। समुचितं विकल्पं पश्यामः चेत् भाषायाः यदि व्याकरणस्य प्रमुखं कार्यं भवति चेत् तद् भवति भाषायाः विश्लेषणम् इति भवति एव। भाषायाः विश्लेषणमेव व्याकरणं करोति। परवर्ती प्रश्नः अस्ति छात्राणां मौखिकविकासार्थम् अधोलिखितेषु कः कार्यकलापः सर्वन्यूनं महत्त्वपूर्णम् अस्ति। छात्राणां मौखिककौशलस्य विकासार्थम् अधोलिखितेषु कः कार्यकलापः सर्वन्यूनं महत्त्वम् अस्ति आवहति। एकस्य वस्तुनः वर्णनं, स्वशब्दे कथाकथनं, शिक्षकस्य अनुकथया पुनरुच्चारणम्, एकस्य घटनाक्रमस्य वर्णनं। पश्यामः चेत् अत्र एव तृतीयविकल्पः एव एकस्य वस्तुनः वर्णनम्। एतद्वारा अपि छात्राणां भाषणकौशलस्य विकासं कर्तुं शक्नुमः, आकलनं कर्तुं शक्नुमः। स्वशब्दे कथाकथनम् अनेन अपि छात्राणां भाषणकौशलस्य अपि विकासं कर्तुं शक्नुमः, मूल्याङ्कनमपि कर्तुं शक्नुमः। एकस्य घटनाक्रमस्य वर्णनम्, एतद्वारा अपि छात्राणां मौखिककौशलस्य विकासं कर्तुं शक्नुमः। किन्तु यदि वयं सूचयामः तत्र केवलं भवन्तः यथा शिक्षकः वदति तथैव भवन्तः वदन्तु इति, तेन छात्राणां मौखिककौशलस्य विकासः न भवति एव। परवर्ती प्रश्नः अस्ति कण्ठस्थीकरणम् आवश्यकम् अस्ति। कण्ठस्थीकरणं कस्मिन् क्षेत्रे आवश्यकं भवति। अत्र चत्वारः विकल्पाः सन्ति एव नाट्यशिक्षणे, कथाशिक्षणे, व्याकरणशिक्षणे, गद्यशिक्षणे। समुचितं विकल्पं यदि पश्यामः चेत् तत्र समुचितविकल्पः भवति तृतीयविकल्पः एव व्याकरणशिक्षणे एव अधिकाधिककण्ठस्थीकरणस्य आवश्यकता भवति एव। नाट्यशिक्षणे, कथाशिक्षणे, गद्यशिक्षणे एतेषु क्षेत्रेषु न आगच्छति एव कण्ठस्थीकरणप्रक्रिया। यदि व्याकरणस्थाने यदि श्लोकं ददाति, पद्यं ददाति चेत् पद्यं चेतुं भवन्तः शक्नुवन्ति। किन्तु पद्यम् अथवा व्याकरणं भवति चेत् व्याकरणमेव चयनं कुर्वन्तु एव। परवर्ती प्रश्नमस्ति मौनवाचनस्य उद्देश्यम् अस्ति। मौनवाचनस्य किम् उद्देश्यम् अस्ति। वाचनगते वर्धनं, वाचनस्य गते नियन्त्रणं प्राप्नुयुः, शुद्ध उच्चारणस्य सम्पादने सहायता प्रदानं, विरामादिचिह्नानां प्रयोगज्ञानं। मौनवाचनस्य उद्देश्यं विरामचिह्नादि विषये कदापि ज्ञातुं न शक्नुमः। शुद्ध उच्चारणमपि ज्ञातुमपि न शक्नुमः। यतो हि सः मौनमस्ति, स उच्चारणं कथं करोति कथं ज्ञातुं शक्नुमः एव। अतः तृतीयचतुर्थविकल्पः न भवति एव। वाचनस्य गते नियन्त्रणं प्राप्नुयुः एतदपि न भवति। यतो हि तस्य गति किम् अस्ति वयं ज्ञातुं यदा न पारयामः तदा नियन्त्रणं तत्र कथं स्थापयामः। अतः सम्यक् विकल्पः वाचनगते वर्धनं। यदा मौनवाचनं भवति तदा बहु क्षिप्रगत्या छात्राः वदन्ति एव, क्षिप्रगत्या पठन्ति, शीघ्रातिशीघ्रं पठितुम् अर्हन्ति एव। सम्यक् विकल्पः वाचनगते वर्धनम् इति भवति एव। परवर्ती प्रश्नः अस्ति भाषाकौशलस्य विकासार्थं करणीयं पठनम्, उच्चारणं, लेखनं, श्रवणं। समुचितविकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। भाषाकौशलस्य विकासार्थं किं कर्तुं शक्नुमः। भाषा इति नास्ति, भाषणम् इति भवितुम् अर्हति। भाषणकौशलस्य विकासार्थं किं करणीयम् अस्ति।
सम्यक् विकल्पः अत्र भवति उच्चारणज्ञानं भाषणकौशलस्य विकासार्थं वयम् अधिकाधिक उच्चारणाय ध्यानं दद्मः चेत् भाषणकौशलस्य विकासः भवति एव। परवर्ती प्रश्नः अस्ति छात्रः कस्मिन् सिद्धान्ते सक्रियः भवति। कश्चन छात्रः कस्मिन् सिद्धान्ते सक्रियः भवति। अत्र समुचितम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अभिप्रेरणाः सिद्धान्ते, रुचेः सिद्धान्ते, प्रयत्नः सिद्धान्ते, क्रियाशीलतायाः सिद्धान्ते। समुचितविकल्पः अत्र भवति क्रियाशीलतायाः सिद्धान्ते इति। पश्यन्तु कथं भवति। क्रियाम् इत्युक्ते कार्यं करोति। छात्राय वयं दद्मः एव एतद् निर्माणं करोतु नाम पाठनाय अस्ति गृहस्य विषयः अस्ति अतः एकस्य गृहस्य विषये निर्माणं करोतु इति वयं तेषां कृते वदामः चेत् सः तत्र किं करोति गृहस्य निर्माणक्षेत्रे प्रारम्भं करोति। एवं प्रकारेण सः किं करोति चित्रमेकं निर्माति एव। एवं प्रकारेण तु न करोति बहु सम्यक् रूपेण करोति। अहं तु एकम् उदाहरणमेव स्थापितवान् एव। अतः क्रियाशीलतायाः सिद्धान्ते एव छात्रः किं करोति नाम अधिकः सक्रियः एव भवति एव अन्य सिद्धान्तापेक्षया। संस्कृतशिक्षणस्य प्रमुख उद्देश्यो अस्ति रक्षात्मक ज्ञानात्मक सृजनात्मक उपयुक्तेषु सर्वे। समुचितम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। संस्कृतशिक्षणस्य प्रमुखम् उद्देश्यम् अस्ति उपयुक्तेषु सर्वे अपि भवति एव यतोहि ज्ञानात्मकम् अस्ति सृजनात्मकः अस्ति रक्षात्मकः अस्ति अतः समुचितविकल्पः अत्र चतुर्थविकल्पः भवति। मित्राणि एतदेव अद्यतनं सत्रम् आसीत् यत्र वयं चर्चां कृतवन्तः 30 प्रश्नानां विषये। पुनश्च मिलामः आगामि सत्रे। तावत्पर्यन्तं विरमामि। जयतु भारतं वदतु संस्कृतं। वन्दे मातरं। धन्यवादः मित्राणि। नमस्कारः।